भगवति त्वामहं यशोयुतां वन्दे यशोयुतां वन्दे। जयोस्तु ते श्रीमहन्मङ्गले शिवास्पदे शुभदे। स्वतन्त्रते भगवति त्वामहं यशोयुतां वन्दे यशोयुतां वन्दे। हे अधम रक्त रंजिते सुजन पूजिते त्वत्कृते मृत्यु खलु जन्म। त्वद्विना जन्म किल मृत्युः त्वयि सकल चराचरं शरणम्। दर्शकाः अभिवादनं स्वाधीनता पर्व प्रसंगेऽस्मिन् अहमस्मि सत्यप्रिया। अहं छात्र सुनील जोशी। भारतस्य 70तमः स्वातन्त्र्यदिवसः आसन्नप्रायः। देशभक्तिभरिताः वार्ताः अशेष भारतम् उत्साहयन्ति। दिशश्चापि राष्ट्रप्रेम परिप्लुताः दरीदृश्यन्ते। राष्ट्रभक्ति भावनया उद्वेलिताः एव वयम् अद्यतनीम् एनां वार्तावलीं स्वाधीनता पर्व विशेषाङ्कत्वेन प्रस्तौमः। भो दर्शकाः, स्वतन्त्रता समुल्लासिकायाम् अस्यां विशिष्ट वार्तावल्याम् अद्य विविध प्रभागाः अपि राष्ट्रप्रेम रञ्जिताः। अलं प्रस्तावनया दर्शकाणाम् उत्कण्ठा सपद्येव प्रशमनीया। तर्हि अग्रेसरामः वैश्विक घटना संसूचकं प्रवाहि वार्ताक्रमं प्रति। कश्मीर प्रकरणे प्रधानमन्त्रिणः आध्यक्ष्ये सम्पन्ने सर्वदलीयोपवेशने श्रीमोदिना प्रतिपादितं यत् पाकिस्तानाधिकृतं कश्मीरं भारतस्यैव अभिन्नाङ्गं वर्तते। सम्प्रति च समयः सम्प्राप्तः बलूचिस्ताने पाकिस्तानीय दमनचक्राणां तथ्योद्घाटनस्य। स्वाधीनताया 70तमवर्षपूर्त्यवसरे दिल्ल्याम् इण्डिया गेट स्थले भारत पर्व नामधेयः भव्य समारोहः समायोज्यते। अस्योत्सवस्य शुभारम्भे केन्द्रीय मन्त्रिणः वेङ्कय्या नायडुः, मनोहर पर्रिकरः, महेश शर्मा च सम्मिलिताः अभूवन्। अस्य मासस्य 12 दिनाङ्कतः 18 दिनाङ्कपर्यन्तं प्रचलिष्यमाणेऽस्मिन् समारोहे भूरि सांस्कृतिकाः कार्यक्रमाः समायोज्यन्ते। मणिपुरे AFSPA इति सशस्त्र सैन्य विशेषाधिकार विधेः प्रवर्तनं विरुध्य विगत 16 वर्षेभ्यः अनशनरता सामाजिक कार्यकर्त्री इरोम शर्मिला अनशनं समापितवती। इरोम शर्मिलायै न्यायालयेन निजी प्रतिभूत्यां विमोचनमपि अनिज्ञातम्। रियो ओलम्पिक आयोजने भारतीय पुरुष हॉकी दलेन तृतीय द्वन्द्वे अर्जेन्टिना दलं पराजितम्। अनेन प्रकृष्ट विजयेन सममेव भारतं प्रागुपान्तचक्रे सम्प्रविष्टम्। तरणपटुः तरणस्पर्धायाः ऐन्द्रजालिकः माइकल फेल्प्सः पुनरपि निजम् अद्भुतं सामर्थ्यं प्रदर्शयन् रियो ओलम्पिक आयोजने 200 मीटर मितायां तरणस्पर्धायां पदकं व्यजयत्। अनेन सहैव तस्य पदकानां संख्या समेध्य 22 जाता। पोलेण्ड् देशस्य लियोनचिन् नगरे एका 5 दिवसात्मिका कार्यशाला समायोजिता। अस्यां कार्यशालायां संस्कृत अक्षरज्ञानं, वर्णमाला, देवनागरी लिपिः, शब्दरूपाणि, धातुरूपाणि, सुभाषितानि, श्रीमद्भागवद्गीतायाः श्लोकोच्चारणम् इत्यादि विषयेषु विचारसम्मर्शो जातः। सिडनी नगरस्थेन जॉन कोलेट् विद्यालयस्य प्राथमिक विभागेन वार्षिक कार्यक्रमे संस्कृत मन्त्रोच्चारण प्रतियोगितायाः आयोजनं कृतम्। अस्यां प्रतियोगितायां प्रथमकक्षातः षष्ठीकक्षापर्यन्तम् अधीयानैः छात्रैः ऋग्वेद, यजुर्वेद, ऐतरेय, तैत्तिरीय, मुण्डक, केनादि उपनिषदां केचन विशिष्टमन्त्राः प्रस्तुताः। अवसरेऽस्मिन् सिडनी नगरे भारतस्य उपवाणिज्यदूतः राजीव कुमारः विशिष्टातिथित्वेन उपातिष्ठत। स्वतन्त्रता नायकेषु ध्रुव इव अचलपदमलङ्करोति हुतात्माग्रणी चन्द्रशेखर आजादः। विंशे शताब्दे 31 वर्षे फेब्रुवरी मासीयः 27 दिवसः। इलाहाबादीयम् अल्फ्रेड् पार्क् स्थलम्। चन्द्रशेखर आजादः सुखदेवराजश्च रणनीतिनिर्धारणे रतौ आस्ताम्। अवसरम् अन्वेष्टुकामाः आङ्ग्लाधिकारिणः निश्शेषमपि तत्क्षेत्रं परिधिकृत्य कटिबद्धाः आसन्। तस्मिन्नेव काले उभयतः तुमुलगोलिकाप्रहाराः प्रारभन्त।
सजीवोऽहम् आङ्ग्लशासनेन न कथञ्चिदपि निगडनीयः इति सङ्कल्पितमासीत् आज़ादेन। तच्चानुसृत्य भुशुण्डिगतया अन्तिमगोलिकया आत्मानं प्रहृत्य स्वाधीनतासङ्गरे आत्माहुतिरर्पिता अमुना चन्द्रशेखरेण। मध्यप्रदेशे भाभराग्रामे लब्धजन्मनः चन्द्रशेखर आज़ादस्य निखिलमपि जीवनं वीरश्री साहसयोः महागाथारूपमस्ति। विंशे शताब्दे एकविंशे वर्षे महात्मगान्धिना असहयोगान्दोलनम् आकारितमासीत्। तदानीं वयसः केवलं 14 एव वर्षमापन्नः स्फूर्तिसंवलितः चन्द्रशेखरः आन्दोलनेऽस्मिन् सक्रियोऽभूत्। असौ निगृहीतः, तदीयं च नाम परिपृष्टम्। चन्द्रशेखरस्य उत्तरमाकर्ण्य आङ्ग्लाधिकारिणोऽपि स्तब्धतां गताः। उत्तरं तु एवमासीत्: नाम आज़ादः, पितुर्नाम स्वतन्त्रता, निवासस्थलं कारागारः। असौ 15 वारं वेत्रप्रहारैः प्रताडितः। चन्द्रशेखरेण सह आज़ाद इति नाम सम्पृक्तम्। मित्रैस्तु चन्द्रशेखरः पण्डितजी इति नाम्नापि अभिधीयते स्म। विंशे शताब्दे 25 वर्षे ऑगस्ट मासीये 9 दिने तेन काकोरीकाण्डम् अनुष्ठितम्। तदनन्तरम् 28 वर्षे सेप्टेम्बर् मासीये 8 दिने दिल्ल्याः फिरोजशाह कोट्ला प्राङ्गणे हिन्दुस्तान सोशलिस्ट् रिपब्लिकन् असोसियेशन् इति संस्था संस्थापिता। चन्द्रशेखर आज़ादश्च अस्याः प्रमुखत्वेन वृतः। तेन च आन्दोलनमिदम् अभिनवलक्ष्योन्मुखं विहितम्। सैण्डर्स् हत्याकाण्डे, असेम्ब्ली इति अधिसभायां च विस्फोटकाण्डेऽपि आज़ादस्य मुख्यभूमिकासीत्। चन्द्रशेखरस्तु स्वीयकृत्यैः सातत्येन आङ्ग्लशासनस्य गर्वापहारकः सिद्धः। एवमुच्यते यदाज़ादस्य अन्त्ययात्राप्रसङ्गे एतावान् महान् जनसागरः आविर्भूतः आसीत् येन इलाहाबादस्य राजमार्गाः अपि जनप्रवाहावरुद्धाः अभूवन्। राष्ट्रसेवाकृते आज़ादेन प्रस्थापितः शौर्यसाहसयोः आदर्शः साम्प्रतिकेऽपि काले तरुणेभ्यः अनुकरणीयोऽस्ति। परवशता बन्धमोचनाय प्रेरिताः अमुना भारतीयाः। परवशतायै तु अज्ञानमपि प्रमुखहेतुः। अस्मदीय वार्तावल्यामपि संस्कृतज्ञानेन लोकप्रकाशकोऽस्ति अस्मदीयः संस्कृतशिक्षणक्रमः। नमस्कारः। भवतां भवतीनां च वार्तावल्याः संस्कृतशिक्षणक्रमे पुनः स्वागतम्। आदौ पुनरावृत्तिः। एषः रत्नः पठतु। संस्कृतचन्द्रिका। एषः पठति। एषः किं करोति? एषः पठति। गच्छतु। रत्नः गच्छति। भवती आगच्छतु, पठतु। संस्कृतचन्द्रिका। कृतिः पठति। कृतिः किं करोति? कृतिः पठति। गच्छतु। कृतिः गच्छति। कृतिः किं करोति? कृतिः गच्छति। अहं पठामि। अहं किं करोमि? भवान् पठति। अहं पठामि। वयं पठामः। वयं पठामः। अहं पश्यामि। वयं पश्यामः। भो दर्शका, भवन्तः अपि वदन्तु, भवन्तः किं कुर्वन्ति? वयं पश्यामः। वयं पश्यामः। वयं लिखामः। वयं पठामः। अहं पुस्तकं पठामि। अहं किं पठामि? पुस्तकं पठामि। भवान् आगच्छतु, पठतु। संस्कृतचन्द्रिका। एषः पुस्तकं पठति। एषः किं पठति? एषः पुस्तकं पठति। भवती आगच्छतु, पठतु। संस्कृतचन्द्रिका। एषा पुस्तकं पठति। एषा किं पठति? एषः पुस्तकं पठति। गच्छतु। अहं जलं पिबामि। अहं किं पिबामि? अहं जलं पिबामि। अहं मिष्टान्नं खादामि। अहं मिष्टान्नं खादामि। अहं लेखं लिखामि। अहं लेखं लिखामि। अहं चित्रं पश्यामि। अहं किं पश्यामि? अहं चित्रं पश्यामि।
भवन्तः किं पश्यन्ति? वयं चित्रं पश्यामः। वयं चित्रं पश्यामः। बहुदर्शका भवन्तः अपि वदन्तु। वयं वार्तावलीं पश्यामः। भवन्तः किं पश्यन्ति? वयं वार्तावलीं पश्यामः। एवमेव यथा पुस्तकं भवति, यदा जलं भवति, तथैव नदी नदीं किं भवति? देवीं कणिकां प्रीतिः प्रीतिम् अहं घटिकां पश्यामि। अहं घटिकां पश्यामि। वयं घटिकां पश्यामः। वयं किं कुर्मः? वयं घटिकां पश्यामः। समीचीनम्। एवमेव अत्र आगच्छतु, खादतु। मोहिनी नय्यरः किं खादति? मिष्टान्नं खादति। मोहिनी नय्यरः मिष्टान्नं खादति। समीचीनं, गच्छतु। एषः सूर्यप्रकाशः। सूर्यप्रकाशः किं पिबति? सूर्यप्रकाशः जलं पिबति। समीचीनं। भवान् आगच्छतु, पश्यतु। एषः मयङ्कः। मयङ्कः किं करोति? मयङ्कः पुस्तकं पश्यति। समीचीनं, गच्छतु। एवमेव पुनः अहं चित्राणि दर्शयामि। भवन्तः यथा पुस्तकं, बालः बालं, सूर्यप्रकाशः सूर्यप्रकाशं, मयङ्कः मयङ्कं, तथैव चित्राणि दृष्ट्वा भवन्तः वदन्तु। काकः सम्यक्, गजः पुष्पं पुष्पं, वृक्षः चटका मूषकः। सम्प्रति एकं गीतं। संस्कृतं पठामः संस्कृतिं भजामः, संस्कृतं पठामः संस्कृतिं भजामः, स्मरामो वयं नीतिपुस्तकम्, सत्पथं दिशामः सद्गुणं नयामः, सत्पथं दिशामः सद्गुणं नयामः, वदामो वयं सत्यभाषणम्, भारतं नमामः भारतीं नमामः, भारतं नमामः भारतीं नमामः, नमामो वयं राष्ट्रियं ध्वजम्, साम्प्रतं सम्पन्नेयं कक्षा। आगामि सप्ताहे पुनः मिलिष्यामः। तावत्पर्यन्तं नमस्कारः। भारतगौरवोद्गानं तु वस्तुतः एव अपरिमितम्, असीमितम्, अमर्यादितम्। फलमलं राष्ट्रभक्ति प्रेरितः एव विलक्षणः एकः आधुनिकयुगीनः कविरासीत् कविप्रदीपः। सुमधुरपदैः आबालवृद्धकृते सुगमं काव्यलेखनम् अस्ति अस्य वैशिष्ट्यम्। स्वतन्त्रता संग्रामे सहभागिना अमुना राष्ट्रप्रेम सलिला काव्यगंगा इव प्रवाहितास्ति। कवयस्तु बहवः सन्ति, परं राष्ट्रस्य सर्वविधचेतनायै कटिबद्धाः कवयः विरलाः एव सन्ति। तादृशेष्वेव कविषु राराज्यते रामचन्द्रः नारायणजी द्विवेदी, यो हि कविप्रदीपनाम्ना लोके प्रसिद्धिं गतः। एतस्य च रचनाः भावानुभूतिशून्यमपि जनं भावोद्वेलितं कुर्वन्ति। कोई लाख करे चतुराई, करम का लेख मिटे नारे भाई, करम का लेख मिटे नारे भाई। आसीत् कश्चनान्यतमः कविः प्रदीपो नाम, येन राष्ट्रप्रेमभावः सुललितशब्दैः मूर्तरूपतामापादितः। आओ बच्चों तुम्हें सिखाएं झांकी हिंदुस्तान की, इस मिट्टी से तिलक करो ये धरती है बलिदान की। वंदे मातरम, वंदे मातरम। यस्य गीतैः मानवता सन्देशः जनमानसेषु प्रसारितः।
इंसान का इंसान से हो भाईचारा, यही पैगाम हमारा, यही पैगाम हमारा। भावि प्रजाश्च संस्कार समृद्धिं प्रापिताः। सूरज न बदला, चांद न बदला, ना बदला रे आसमान, कितना बदल गया इंसान, कितना बदल गया इंसान। कस्यांश्चिदपि समविषम परिस्थितौ स्वकर्माचरणं शिक्षयतः कविवर प्रदीपस्य गीतान्यासन् अनुपमेयानि अतुलनीयानि। विंशशताब्दीये द्विषष्टितमे वर्षे भारत चीन युद्धस्य परिणामतः विरचितम् ए मेरे वतन के लोगों इति गीतं निःशेषमपि भारतदेशम् एकसूत्रे संग्रथितुं प्रभावकं सिद्धम्। ए मेरे वतन के लोगों, जरा आँख में भर लो पानी, जो शहीद हुए हैं उनकी जरा याद करो कुर्बानी। ए मेरे वतन के लोगों। स्वाधीनता संघर्ष समये प्रदीप कवेः कविताः युववर्गार्थं नवोर्मि नवस्फूर्ति नवचैतन्याधायिन्यः असिध्यन्। किस्मत् चलचित्रे दूर हटो ए दुनिया वालों इति गीतस्य विरचनम् अनुसृत्य आङ्ग्लप्रशासनेन कविवरमेनं विरुध्य निग्रहणादेशः अपि प्रसारितः आसीत्। आज हिमालय की चोटी से फिर हमने ललकारा है, आज हिमालय की चोटी से फिर हमने ललकारा है। दूर हटो, दूर हटो, दूर हटो ऐ दुनिया वालों, हिंदुस्तान हमारा है। चलचित्रेषु प्रदीप कवेः गीतानां मोहिनी सम्मोहनकरी आसीत्। समं चैव गायकत्वेनापि असौ ख्यातिमान् आसीत्। महात्मा गान्धिनः तत्त्वचिन्तनेनाभिभूय निराडम्बर जीवनचर्याम् अङ्गीकुर्वाणः कविवरेण्यः प्रदीपः स्वीयकृतीनां माध्यमेन लोकमानसेषु अमरपदवीम् अधिरूढोऽस्ति। हम लाए हैं तूफान से किश्ती निकाल के, इस देश को रखना मेरे बच्चों संभाल के। हम लाए हैं तूफान से किश्ती निकाल के, इस देश को रखना मेरे बच्चों संभाल के। सत्यमेव कवेरस्य गीतानि श्रुत्वा यदि पाषाणाः द्रवायन्ते तर्हि वयं तु मनुजाः एव। भारतं प्रतिभामण्डितं कविमेनं न हि विस्मर्तुं शक्नोति। चिरस्मरणीयोऽयं वन्दनीयोऽयम्। अस्माकीनं भारतमिदं प्राणेभ्यो अपि प्रियतमम् अस्मभ्यम्। सुनील, अस्मदीयं स्पर्धागीतमपि इदमेव लक्षयति। भारत हमको जान से प्यारा है, सबसे न्यारा गुलिस्तां हमारा है। सदियों से भारत भूमि दुनिया की शान है, भारत माँ की रक्षा में जीवन कुर्बान है। भारत हमको जान से प्यारा है, सबसे न्यारा गुलिस्तां हमारा है। दर्शकाः, अस्य गीतस्य गेयतानुकूलः मौलिकानुवादः भवद्भिः अस्य मासस्य 15 दिनं यावत् अर्थात् स्वातन्त्र्यदिनं यावत् अस्मभ्यं प्रेषणीयः। निर्णयश्च तदनु 20 दिनाङ्के घोषयिष्यति। एषा तु मदीया मातृभूः, स्वर्गादपि गरीयसी। जानाति भवान्, कविना इकबालेन बहुकालपूर्वमेव भारतदेशः सारे जहां से अच्छा हिन्दोस्तां हमारा इति पद्यपङ्क्तिभिः प्रख्यापितोऽस्ति। इदमेव सर्वश्रुतं लोकप्रियं गीतं संस्कृतभाषयापि अनूदितमस्ति। अत्रत्यं च भावसौन्दर्यम् अनुपमम् एव राजते। दर्शकाः, आसेवन्तां गीतमाधुरीम् अनुज्ञापयन्तां च अस्मान् स्वातन्त्र्यपर्व कृते शुभाशयाः। नमो नमः। जय हिंद।
सर्वलोकेषु रम्यम् हि भारतमस्मदीयं मदीयम् सर्वलोकेषु रम्यम् हि भारतमस्मदीयं मदीयं सर्वलोकेषु रम्यम् बुल्बुलो हि न सर्वे देशेषु नस्तव कमदीयम् सर्वलोकेषु रम्यम् हि भारतमस्मदीयं मदीयं सर्वलोकेषु रम्यम् पर्वतो हि सर्वोच्चः विहाय शशिरचुम्बी पर्वतो हि सर्वोच्चः विहाय शशिरचुम्बी स्वप्रहरेण सुवीराः सुसैनिकास्मदीया मदीया सर्वलोकेषु रम्यम् हि भारतमस्मदीयं मदीयं सर्वलोकेषु रम्यम् क्रोडे च क्रीडरता नैत्यः सहस्रधाराः क्रोडे च क्रीडराता नद्यः सहस्रधारा शपुष्टप्राणैः शनीरैः स्वर्गमिदं मुदितमुदितम् सर्वलोकेषु रम्यम् हि भारतमस्मदीयं मदीयं सर्वलोकेषु रम्यम् धर्मशमेन शिक्षा वैरितनो विधेया धर्मशमेन शिक्षा वैरितना विधेया हिन्दी वयं च स्वभूमिः भारतमस्मदीयं मदीयम्